श्रीगुरुभ्यो नमः। अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्तायस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्। जिज्ञासाधिकरणस्य अद्य अन्तिमः पाठः वर्तते। अग्रिमसप्ताहादारभ्य जन्माद्यधिकरणम् अस्माभिः पठ्यते। ह्यः अस्माभिः किं चिन्तितम् एतावता इत्युक्ते ब्रह्म प्रसिद्धम् अस्ति। पूर्वपक्षिणा विकल्पः कृतः आसीत्, ब्रह्म प्रसिद्धम् अथवा अप्रसिद्धम्। यदि ब्रह्म प्रसिद्धम् तर्हि नैव जिज्ञासितव्यम्, यदि ब्रह्म अप्रसिद्धम् तर्हि नैव शक्यते जिज्ञासितुम् इति तेन विकल्पः कृतः आसीत्। उभयथापि सिद्धान्तिनां निकटे तत्र उत्तरं नास्ति इति सः चिन्तितवान्, किन्तु ह्यः अस्माभिः दृष्टं सिद्धान्तिना प्रथमः पक्षः स्वीकृतः अस्ति। ब्रह्म प्रसिद्धं वर्तते। तत्र प्रसिद्धम् इत्यस्य प्रमितम् इति अर्थः न स्वीकर्तव्यः। धर्मि ज्ञानम् अपेक्षितम्, विशेष्यस्य ज्ञानम् अपेक्षितम्, तत्तु अस्ति। वेदान्तवाक्यात् ब्रह्म प्रसिद्धं वर्तते, तर्हि तस्य जिज्ञास्यत्वं न स्यात् इति एकः प्रश्नः। तत्र किम् उत्तरम् इति अद्य अस्माभिः पठनीयं वर्तते। एतावत्पर्यन्तं तत्पदार्थस्य प्रसिद्धिः कथमस्ति इति उपपादितम् अस्ति। त्वं पदार्थस्य च प्रसिद्धिः कथमस्ति इत्यपि उपपादितम्। इदानीं ब्रह्मणः प्रसिद्धत्वेपि अजिज्ञास्यत्वं तावत् न आयाति इति अद्यतनः विचारः। संक्षेपेण सिद्धान्तिनाम् अभिप्रायं वदामि। यद्यपि ब्रह्म प्रसिद्धं वर्तते, किन्तु ब्रह्मस्वरूपं कीदृशम् इत्यत्र वादिनां विप्रतिपत्तयः वर्तन्ते। तर्हि विप्रतिपत्तिनिरासाय अवश्यं विचारः कर्तव्यो भवति, ब्रह्ममीमांसा कर्तव्या भवति। तदर्थम् इदं शास्त्रमारभ्यते इति सिद्धान्तिभिः वक्तव्यम्। तर्हि कथं विप्रतिपत्तयः सन्ति? वादिनां तत्र तत्र कानि मतानि सन्ति, सिद्धान्तिनां तत्र किं मतम् इत्येतत् सर्वम् अद्य वयं पठामः। ह्यः अन्ततो गत्वा अस्माभिः इदं पठितमासीत्, आत्मा च ब्रह्म इति। कुतः? तदः त्वमा सामानाधिकरण्यात् इति। तत्त्वमसि इति महावाक्ये तदः त्वमा सामानाधिकरण्यं वर्तते। कोऽर्थः? तत्पदस्य त्वं पदेन सह सामानाधिकरण्यं वर्तते, समानविभक्त्यन्तत्वं वर्तते। अतः असति बाधके तयोः पदार्थयोरपि ऐक्यं वाच्यम् इति स्थितिः। तर्हि अन्ततो गत्वा तत्पदार्थोऽपि प्रसिद्धः, त्वं पदार्थोऽपि प्रसिद्धः। तथापि विचारः कर्तव्यः वर्तते। कुतः इत्युक्ते तद्विशेषं प्रति विप्रतिपत्तेः इति अद्य पश्यामः। तत्र पश्यन्तु, आक्षेप्ता प्रथमकल्पाश्रयं दोषम् आह इति मूलभाष्यं मया पठ्यते। आत्मा च ब्रह्म इति जातं, तत ऊर्ध्वं मूले वर्तते। यदि तर्हि लोके ब्रह्म आत्मत्वेन प्रसिद्धमस्ति ततः ज्ञातमेव इति अजिज्ञास्यत्वं पुनरापन्नम्। लोके ब्रह्म
आत्मत्वेन प्रसिद्धमस्ति यदि तर्हि तत् ज्ञातमेव। तर्हि ज्ञातत्वादेव तस्य जिज्ञास्यत्वं जिज्ञासा विषयत्वं न भवति इति मूल भाष्यस्य अर्थः। तत्र संगतिं लिखन्ति भामतीकाराः। आक्षेप्ता प्रथमकल्पाश्रयं दोषमाह। प्रथमः कल्पः कः आसीत्? ब्रह्म प्रसिद्धम् इति प्रथमः कल्पः। ब्रह्म अप्रसिद्धम् इति द्वितीयः विकल्पः। तर्हि प्रथमे विकल्पे कः दोषः उक्तः आसीत्? आक्षेप्त्रा इत्युक्ते ब्रह्मणः अजिज्ञास्यत्वं स्यादिति। तदेव इदानीं निरूपयति। यदि तर्हि लोके ब्रह्म आत्मत्वेन प्रसिद्धमस्ति ततो ज्ञातमेव इति अजिज्ञास्यत्वं पुनरापन्नम् इति भगवत्पादैर्लिखितम्। अत्र इदं ज्ञातव्यं, लोके ब्रह्म आत्मत्वेन प्रसिद्धमस्ति इति भगवत्पादैः लिखितं वर्तते। कः सः लोकः? किमर्थमयं प्रश्नः उद्भवति इत्युक्ते प्रागुक्तरीत्या लौकिकप्रमाणेन किञ्चित् वस्तु प्रसिद्धं चेदपि तद्विषयकः विचारः कर्तुं शक्यते, किन्तु स्वतः प्रामाण्येभ्यः अपौरुषेयेभ्यः वेदान्तेभ्यः ब्रह्मणः प्रसिद्धिरस्ति न वा इति खलु पूर्वपक्षिणा विकल्पः कृतः आसीत्। तर्हि वेदान्तेभ्यः प्रसिद्धमस्ति न वा इति प्रश्नः कृतः। कथम् इदानीं वक्तुं शक्यते लोके ब्रह्म आत्मत्वेन प्रसिद्धमस्ति? अतः कः लोकः विवक्षितः अस्ति अत्र? तदर्थं भामतीकाराः स्पष्टं वदन्ति, अध्यापक अध्येतृ परम्परा लोकः। लोकः इत्युक्ते पुनरपि पामराः जनाः न स्वीकर्तव्याः अत्र लोकपदेन, किन्तु अध्यापक अध्येतृ परम्परा। यतोहि वेदान्तेभ्यः प्रसिद्धिः वाच्या वर्तते, तर्हि एतादृशः एव लोकः स्वीकर्तव्यः। तर्हि वेदान्तेभ्यः प्रसिद्धम् अस्ति यदि इत्येव तस्य वाक्यस्य अर्थः। तत्र तत्त्वमसि इति वाक्यात् यदि ब्रह्म आत्मत्वेन प्रसिद्धमस्ति, तत्त्वमस्यादि वाक्यात् इति कथं लब्धम् इत्युक्ते लोकपदस्य यदि अध्यापक अध्येतृ परम्परा इति अर्थः उच्यते तर्हि वेदान्तवाक्यमेव तैः स्वीकृतं। तत्त्वमसि इति वाक्यात् यदि ब्रह्मात्मत्वेन इति कृपया न पठन्तु, ब्रह्म आत्मत्वेन प्रसिद्धमस्ति तर्हि इति वाक्यशेषः अस्माभिः पूरणीयो वर्तते। पश्यन्तु, अत्रापि किञ्चित् चिन्तनीयमस्ति। आत्मा ब्रह्मत्वेन प्रसिद्धः अस्ति इति वक्तव्यम् आसीत्, किन्तु भगवत्पादैः किं कृतं? ब्रह्म आत्मत्वेन प्रसिद्धमस्ति इत्युच्यते। अत्र सूक्ष्मः अंशः कश्चित् वर्तते। जीवब्रह्मणोः अभेदबोधकानि यानि महावाक्यानि सन्ति खलु, वयं साधारणया रीत्या जानीमः जीवेश्वरयोः अभेदं बोधयन्ति, चैतन्याभेदं बोधयन्ति इति सामान्यतः अस्माभिः ज्ञायते। किन्तु सम्यक् आलोचयामः चेत् इदं तत्र अवधेयं वर्तते अस्माभिः सर्वैः, यत् किम् उद्दिश्य किं विधीयते। तत्पदार्थम् उद्दिश्य त्वं पदार्थैक्यं विधीयते वा, त्वं पदार्थम् उद्दिश्य तत्पदार्थैक्यं विधीयते वा? किम् उद्दिश्य किं विधीयते? आत्मा आत्मानम् उद्दिश्य ब्रह्मत्वं विधीयते वा, ब्रह्म उद्दिश्य आत्मत्वं विधीयते वा इत्युक्ते इदं स्मरन्तु। तत्त्वमसि इत्यत्र अन्वयः त्वं तत् असि इति अन्वयः अस्ति। त्वं तत् असि इति अन्वयः। असि इति मध्यमपुरुषप्रयोगः वर्तते खलु, अतः त्वम् इति तत्र कर्तृपदं स्वीकर्तव्यं। त्वं तदेव असि इति। तत् इति पदं यदि कर्तृबोधकं स्यात् तर्हि तत्त्वम् अस्ति इति वक्तव्यमासीत्, किन्तु तत्त्वमसि इति उच्यते। असिना किं ज्ञातुं शक्यते इत्युक्ते जीवात्मानम् उद्दिश्य तस्य ब्रह्मत्वं बोध्यते, तर्हि आत्मानम् उद्दिश्य ब्रह्मत्वं बोध्यते। आत्मा ब्रह्मत्वेन प्रसिद्धः अस्ति वेदान्तवाक्येषु। सर्वत्रापि कञ्चित् मुमुक्षुम् उपदिशति खलु महावाक्यं वा गुरुर्वा, तर्हि इदम् अवश्यं स्मर्तव्यम्।
आत्मा ब्रह्मत्वेन सर्वत्र व्यपदिश्यते। प्रकृते भगवत्पादैः किं कृतम्? आत्मा ब्रह्मत्वेन प्रसिद्धः अस्ति इति वक्तव्यमासीत्, किन्तु भगवत्पादैः किं कृतं? ब्रह्म आत्मत्वेन प्रसिद्धमस्ति इति उक्तं। तत्र किं स्वारस्यं, किं बीजम् इति भामतीकाराः अग्रे वदन्ति। पश्यन्तु, आत्मा ब्रह्मत्वेन इति वक्तव्ये ब्रह्म आत्मत्वेन इति अभेद विवक्षया गमयितव्यम् इति। यद्यपि आत्मा ब्रह्मत्वेन प्रसिद्धः अस्ति इति वक्तव्यमासीत्, तथापि द्वयोरभेदो वर्तते इति सूचयितुम्, इति ज्ञापयितुम्, इति द्योतयितुं भगवत्पादैः ब्रह्म आत्मत्वेन प्रसिद्धमस्ति इति उच्यते। एतदर्थम् एकम् उदाहरणम् अहं वदामि। यदि भवद्भिः अद्वैतसिद्धिग्रन्थस्य मङ्गलं पठितं स्यात् तर्हि विष्णुर्विकल्पोज्झितः इति तत्र अस्ति। विष्णुः इति पदस्य जीवः इत्यर्थः वर्तते इति व्याख्यानपरम्परा सम्प्रदायानुसारेण प्रवर्तते। विष्णुः व्यापकं जीवस्वरूपम् इति वदन्ति। तर्हि जीवः विकल्पोज्झितः इत्येव उच्यताम्। यदि विष्णुपदेन जीवः एव विवक्षितः अस्ति तर्हि किमर्थं तत्र विप्रतिपत्तिः उद्भावनीया? साक्षात् जीवो विकल्पोज्झितः इति उच्यताम् इत्युक्ते तत्र समाधानम् उच्यते। यद्यपि विष्णुपदेन जीवः एव विवक्षितः, यद्यपि च जीवो विकल्पोज्झितः इति उच्यते चेत् छन्दोभङ्गोऽपि न भवति, तथापि द्वयोरभेदः अपि सूचनीयः इत्येतदर्थं जीवे बोधनीये विष्णुः इति पदं प्रयुक्तं ग्रन्थकारैः इति तत्र यथा समाधानं तद्वदत्रापि वर्तते। यद्यपि आत्मा ब्रह्मत्वेन प्रसिद्धः इति वक्तव्यमासीत्, तथापि द्वयोरभेदः सूचनीयः इत्येतन्मनसि निधाय भगवत्पादैरुक्तं ब्रह्म आत्मत्वेन प्रसिद्धमस्ति इति। पश्यन्तु, पुनः पङ्क्तिं पठामि। तत्र तत्त्वमसि इति वाक्यात् यदि ब्रह्म आत्मत्वेन प्रसिद्धमस्ति, आत्मा ब्रह्मत्वेन इति वक्तव्ये ब्रह्म आत्मत्वेन इति अभेदविवक्षया गमयितव्यम् इति। तर्हि इदानीम् एतावत्पर्यन्तं किं जातम्? आक्षेप्ता प्रथमविकल्पः स्वीक्रियते चेत् यो दोषः भवति तं दोषम् उक्तवान् आक्षेप्ता। इतः परं सिद्धान्तिना परिहारः कर्तव्यः। तर्हि परिहरति इति परिहारग्रन्थः आरभ्यते। परिहरति न, किं परिहरति इति सम्यक् स्मरन्तु। ब्रह्म प्रसिद्धमस्ति इति चेत् न इति नास्ति, प्रसिद्धमस्ति इति तु अस्माभिरपि स्वीक्रियते। अजिज्ञास्यत्वं परिहरति। ब्रह्मणः प्रसिद्धिरस्ति चेदपि अजिज्ञास्यत्वं सुतरां नास्ति। अजिज्ञास्यत्वम् आपतेत् इति त्वया उक्तं खलु, तत् मया नाङ्गीक्रियते। तत्र परिहारः मया उच्यते। परिहरति न इति। कुतः? कस्मात् हेतोः? कस्मात् कारणात्? तद्विशेषं प्रति विप्रतिपत्तेः। भोः धर्मी प्रसिद्धः अस्ति चेदपि तस्मिन् को विशेषः वर्तते, तस्य स्वरूपं कीदृशं वर्तते, विशेषणतया किं भाति इत्यत्र वादिनां महती विप्रतिपत्तिः वर्तते। इतः परं का नाम विप्रतिपत्तिः? सा च विप्रतिपत्तिः संशयस्य बीजं कथं भवति इत्येतत् सर्वं निरूप्यते। सरलः विचारः अस्ति। तदनेन विप्रतिपत्तिः साधक बाधक प्रमाण अभावे सति संशय बीजम् उक्तम्। पश्यन्तु, विप्रतिपत्तिः संशयस्य बीजं। का नाम विप्रतिपत्तिः? विरुद्धार्थ प्रतिपादक वाक्यद्वयं विप्रतिपत्तिः इत्युच्यते। शब्दो नित्यः न वा, प्रामाण्यं स्वतः गृह्यते न वा इति विप्रतिपत्तिवाक्यस्य उदाहरणानि। विप्रतिपत्तिवाक्यं श्रुत्वा संशयो भवति, विप्रतिपत्तिजन्यः संशयः इति सः उच्यते। तर्हि संशयस्य बीजं किं? विप्रतिपत्तिः। किन्तु विप्रतिपत्तिः कदा संशयं जनयेत्? साधक प्रमाणमपि नास्ति, बाधक प्रमाणमपि नास्ति चेत् विप्रतिपत्तिः संशयं जनयेत्। शब्दस्य नित्यत्वे यदि किञ्चित् प्रमाणं मम निकटे वर्तते तर्हि शब्दो नित्यः न वा इति विप्रतिपत्तिवाक्यं श्रुत्वा मम संशयो न जायेत। यदि शब्दस्य नित्यत्वं नास्ति इति बाधकं प्रमाणं वा यदि मम निकटे वर्तेत तर्हि शब्दो नित्यः न वा इति विप्रतिपत्तिवाक्यं श्रुत्वा मम संशयो न जायेत। तर्हि विप्रतिपत्तिः कदा संशयबीजं? साधक प्रमाण अभावे सति बाधक प्रमाणस्य च अभावे सति विप्रतिपत्तिः संशयस्य बीजं, संशयं जनयति, संशयस्य मूलम् इति अनेन सूचितं भवति। तदनेन विप्रतिपत्तिः
साधक बाधक प्रमाण अभावे सति संशय बीज मुक्तम ततश्च संशयात् जिज्ञासा उपपद्यते इति भावः। इदानीं कश्चित् संशयः अस्ति चेत् सः संशयः मया अपाकर्तव्यः, संशयम् अपाकर्तुं मम जिज्ञासा भवति, अनन्तरं मया विचारः क्रियते इति तत्र क्रमः अस्ति। विप्रतिपत्तिवाक्यं श्रुत्वा संशयो जायते, ततश्च जिज्ञासा भवति, तद् अनन्तरं विचारः क्रियते इति कश्चित् क्रमः अस्ति। इदानीं पश्यन्तु, अत्र एकः शास्त्रीयः अंशः ज्ञातव्यः। यथा मया उक्तं विप्रतिपत्तिजन्य संशये विशेष्यतया यत् भासते तदेव धर्मी इति अस्माभिः ह्यः व्यवह्रियमाणमासीत्। तद्विषये कश्चित् प्रश्नोऽपि पृष्टः आसीत्। तर्हि धर्मी प्रसिद्धो भवेत्, सर्वैः वादिभिः अङ्गीकृतः भवेत्, तद्विशेषः कः, तत्र किं विशेषणतया प्रतीयते, तस्य स्वरूपं किम् इत्यस्मिन् अंशे मतभेदः भवितुम् अर्हति। धर्मी कश्चित् अभ्युपेयः एव सर्वैः तान्त्रिकैः कश्चित् धर्मी अङ्गीक्रियते चेत् तं धर्मिणं विशेष्यम् आदाय उपजीव्य तद्विशेषः कः, तत्र विशेषणतया किं भाति, तस्य स्वरूपं किम् इत्यादि विप्रतिपत्तयः, तत्र के धर्माः सन्ति इति विप्रतिपत्तयः भवितुम् अर्हन्ति। तदेव सूचयन्ति विवादाधिकरणं धर्मी सर्वतंत्र सिद्धांत सिद्धः अभ्युपेयः। इदानीम् आत्मा इति कश्चित् धर्मी अहम् इत्याकारक प्रतीतौ यो विषयः सः इदानीं धर्मी वर्तते। सः सर्वैरभ्युपेयते, आस्तिकाः वा भवन्तु नास्तिकाः वा भवन्तु, ये केऽपि दार्शनिकाः भवन्तु, सर्वैः अहम् इत्याकारक प्रतीतौ यो विषयः सः कश्चित् अङ्गीक्रियते, सर्वैः अङ्गीक्रियते इति कृत्वा सर्वतन्त्र सिद्धान्त सिद्धः इति उच्यते। तद् विशेषः कः इत्यत्र तु मतभेदाः स्युः। देहः एव आत्मा इति कश्चित् वदति, इन्द्रियमेव आत्मा इति अन्यो वदति, कर्ता आत्मा इति अन्यः वदति, भोक्तैव केवलम् इति अन्यः वदति, ईश्वराभिन्नः इति कश्चित् वदति, ईश्वरभिन्नः इति कश्चित् वदति इति तद् विशेषे विप्रतिपत्तिः स्यात्। किन्तु विमतः धर्मी तु सर्वैः एकः अभ्युपेयो भवति। तदेव उक्तं विवादाधिकरणं धर्मी सर्वतन्त्र सिद्धान्त सिद्धः अभ्युपेयः। विवादाधिकरणम् इत्युक्ते विमतम्, विमतम् इत्युक्ते विप्रतिपत्तिजन्य संशये यो विशेष्यतया भासते सः विवादाधिकरणम् इति वा उच्यते। प्राचीनया भाषया विवादाधिकरणम् इति व्यवहारः अस्ति प्राचीनभाषायाम्। अर्वाचीनग्रन्थकारैः विमतम् इति पदप्रयोगः क्रियते। विवादाधिकरणं धर्मी सर्वतन्त्र सिद्धान्त सिद्धः अभ्युपेयः। यदि सः कश्चित् नाङ्गीक्रियते तर्हि किं स्यात्, अन्यथा अनाश्रयाः भिन्नाश्रयाः वा विप्रतिपत्तयः न स्युः इति क्लेशः। कश्चित् धर्मी विप्रतिपत्तिजन्य संशये विशेष्यतया यः प्रतीयते सः मया न आश्रियते चेत् तर्हि विप्रतिपत्तयः न भवितुम् अर्हन्ति। कुतः, का नाम विप्रतिपत्तिः, विरुद्धा हि प्रतिपत्तयः विप्रतिपत्तयः। एकस्मिन् धर्मिणि विरुद्ध नाना धर्म प्रकारक ज्ञानं नाम संशयः, तादृशं संशयं जनयेयुः विप्रतिपत्तयः इति स्थितिः। तर्हि विरुद्धा हि प्रतिपत्तयः विप्रतिपत्तयः ताः अनाश्रयाः वा कथं भवितुमर्हन्ति। धर्मी एव कश्चित् नास्ति चेत्, कश्चित् धर्मी अस्ति चेत् सः नित्यो वा अनित्यो वा, सः सत्यः वा मिथ्या वा इति तत्र विप्रतिपत्तिः कर्तुं शक्येत। अनाश्रया विप्रतिपत्तिः काचित् भवितुम् अर्हति वा, नापि भिन्नाश्रया भवितुम् अर्हति। पश्यन्तु, बुद्धिः अनित्या उत आत्मा नित्यः इति काचित् विप्रतिपत्तिः भवितुम् अर्हति वा, न भवितुम् अर्हति। कुतः, धर्मी एकः अपेक्षितः। एकस्मिन् धर्मिणि धर्माः अनेके विप्रतिपन्नाः सन्ति चेत् क्लेशो नास्ति। अतः उक्तम् अनाश्रयाः भिन्नाश्रयाः वा विप्रतिपत्तयः न भवन्ति। विरुद्धा हि प्रतिपत्तयः विप्रतिपत्तयः न च अनाश्रयाः प्रतिपत्तयो भवन्ति अनालम्बनत्वापत्तेः। कश्चित् आश्रयः एव नास्ति, कश्चित् विषयः एव नास्ति चेत् सा विप्रतिपत्तिः इति वक्तुं शक्यते वा। निर्विषयकं ज्ञानं निर्विषयकः संशयः इति कदाचित् श्रुतं वा। कश्चित् आश्रयः अपेक्षितः, कश्चित् धर्मी अपेक्षितः। न च भिन्नाश्रयाः विरुद्धाः, भिन्नाश्रयाश्चेत् ताः विरुद्धाः न भवन्ति। अर्थात् उदाहरणम् अग्रे एव तैरुक्तम् आत्मा नित्यः उत अनित्या बुद्धिः इति कोऽपि संशयो न भवति। किमर्थं, विरोधः नास्ति खलु अनयोः।
आत्मनि नित्यत्वमस्ति वा अनित्यत्वमस्ति वा इति सम्यक् द्वौ विरुद्धौ धर्मौ एकस्मिन् धर्मिणि आत्मनि प्रकारतया भासेते तर्हि सा विप्रतिपत्तिः उचिता। बुद्धिः अनित्या उत नित्या इति विप्रतिपत्तिः उचिता, किन्तु आत्मा नित्यः अथवा अनित्या बुद्धिः इत्यत्र तु विशेष्यमेव एकं नास्ति खलु। तर्हि द्वयोः प्रकारत्वेन यौ भासेते ते द्वे तौ द्वौ अपि धर्मौ एकस्मिन् विशेष्ये न भासेते खलु। द्वौ अपि धर्मौ एकस्मिन् विशेष्ये विपरीतौ धर्मौ भासेते चेत् एव विप्रतिपत्तिः इत्युच्यते। प्रकृते किं जातं भिन्नाश्रयाः विरुद्धाः न भवन्ति इति कृत्वा विप्रतिपत्तयः इति न उच्यन्ते। तस्यैव उदाहरणं न हि अनित्या बुद्धिः नित्यः आत्मा इति विप्रतिपत्ति। तस्मात् किम् एतावत् पर्यन्तं विप्रतिपत्तेः स्वरूपम् उक्तं, तस्य संशयजनकत्वम् उक्तं। संशयः अस्ति चेत् जिज्ञासा भवति, जिज्ञासा अस्ति चेत् विचारः क्रियते, विचारेण च निर्णयः क्रियते। तर्हि एतावता किमागतम् इत्युक्ते एकेन वाक्येन तत्र संगृह्णन्ति भामतीकाराः। तस्मात् तत्पदार्थस्य शुद्धत्वादेः वेदान्तेभ्यः प्रतीतिः त्वं पदार्थस्य च जीवात्मनः लोकतः सिद्धिः सर्वतंत्र सिद्धान्तः सर्वैः दार्शनिकैः इदम् अभ्युपेयते। इत्युक्ते तस्य स्वरूपे विप्रतिपत्तिरस्ति, किन्तु तत्पदार्थः कश्चिदस्ति, त्वं पदार्थश्च कश्चिदस्ति। ये वेदस्य प्रामाण्यम् अङ्गीकुर्वन्ति तैः तत्पदार्थः कश्चित्। तत्पदार्थः इत्युक्ते तत्त्वमसि इति वाक्ये तत् इति पदेन बोध्यः कश्चित् अङ्गीक्रियते आस्तिकैः। त्वं पदार्थः जीवात्मा स तु प्रत्यक्षतः सर्वस्यापि लोकस्य सिद्धः वर्तते इति सर्वतंत्र सिद्धांत सिद्धः कश्चित् धर्मी अस्ति। तस्य विशेषः कः, तत्र प्रकारतया किं भासते, तस्य स्वरूपं किम् इत्यत्र तु वादिनां तत्र मतभेदो वर्तते। तदाभा एकक्षणं का पंक्तिः, हाँ, तस्मात् तत्पदार्थस्य शुद्धत्वादेः वेदान्तेभ्यः प्रतीतिः त्वं पदार्थस्य च जीवात्मनः लोकतः सिद्धिः सर्वतंत्र सिद्धान्तः। तदाभासत्व अनाभासत्व तत्तद्विशेषेषु परम् अत्र विप्रतिपत्तयः। अत्र अस्मिन् धर्मिणि विप्रतिपत्तयः सन्ति। किं विषयकास्ताः विप्रतिपत्तयः इत्युक्ते या सिद्धिः उक्ता लोकतः सिद्धिः वा वेदान्तेभ्यः सिद्धिः अस्ति इति उक्तं खलु, सा सिद्धिः प्रमात्मिका वा भ्रमात्मिका वा इति विप्रतिपत्तिरस्ति। पश्यन्तु, तदाभासत्व अनाभासत्व तत्पदेन सिद्धिः स्वीकर्तव्या। सा सिद्धिः प्रमात्मिका वा भ्रमात्मिका वा इत्यत्र विप्रतिपत्तिः भवितुम् अर्हति। तत्तद्विशेषेषु च विप्रतिपत्तयः भवितुम् अर्हन्ति। इत्युक्ते ईश्वरः कीदृशः अथवा आत्मा कीदृशः, तत्र कर्तृत्वम् अस्ति उत नास्ति, भोक्तृत्वम् अस्ति उत नास्ति, किं देह एव आत्मा मन एव आत्मा, एतादृश्यः विप्रतिपत्तयः भवितुम् अर्हन्ति। तस्मात् सामान्यतः प्रसिद्धे धर्मिणि विशेषतः विप्रतिपत्तौ युक्तः तद्विशेषेषु संशयः। संशयः अस्ति चेत् जिज्ञासा भवति, जिज्ञासा अस्ति चेत् विचारः क्रियते। इति एवं रूपेण शास्त्रस्य आरम्भणीयत्वम् अत्र उपपादितं वर्तते। इतः परं सरलं भाष्यं वर्तते। तत्र त्वं पदार्थे तावत् विप्रतिपत्तिः दर्शयति देहमात्रम् इत्यादिना भोक्तैव केवलं न कर्ता इत्यन्तेन। पश्यन्तु, मूलं भाष्यं पठामि। तद्विशेषं प्रति विप्रतिपत्तेः इति जातम्। इतः परं देहमात्रं चैतन्यविशिष्टम् आत्मा इति प्राकृताः जनाः लोकायतिकाश्च प्रतिपन्नाः इति आरभ्यते मूलं भाष्यं। तत्र त्वं पदार्थे विप्रतिपत्तिः कीदृशी अस्ति, वादिनां कथं मतभेदाः सन्ति, के वादिनः आत्मस्वरूपं कथं वर्णयन्ति इत्येतत् सर्वं संगृहीतं वर्तते। तर्हि त्वं पदार्थे जीवात्मनि इयं विप्रतिपत्तिः, जीवात्मविषयिणी इयं विप्रतिपत्तिः। जीवात्मा कीदृशः इत्यत्र मतभेदः वर्तते। कियत्पर्यन्तं भोक्तैव केवलं न कर्ता इत्येतावत् पर्यन्तम्। अनन्तरं तत्पदार्थे इत्युक्ते ईश्वरस्वरूपं कीदृशम् अथवा ब्रह्मस्वरूपं कीदृशं तस्मिन्नपि विप्रतिपत्तयः भवन्ति इति क्रमेण प्रतिपाद्यते।
अहं मूलभाष्यस्य संक्षेपेण अर्थं वदामि। तत्र प्राकृताः जनाः पामराः हालिकादयः चार्वाकाश्च किं वदन्ति देहमात्रं चैतन्यविशिष्टम् आत्मा चैतन्यविशिष्टः देहः एव आत्मा शरीरात्मवादिनः इमे तेषां मते आत्मस्वरूपं तादृशं वर्तते। कैश्चित् चार्वाकैः किमुच्यते इन्द्रियाणि एव आत्मा इन्द्रियाणि एव चेतनानि आत्मा इति अपरे चार्वाकाः वदन्ति। कैश्चित् मनसः आत्मत्वं निरूप्यते तदुक्तं मनः इत्यन्ये। विज्ञानवादिनः बौद्धाः विज्ञानमात्रं क्षणिकम् आत्मा इति केचन बौद्धाः वदन्ति। शून्यवादिनः बौद्धाः किं वदन्ति शून्यमात्मा इति वदन्ति। तदनन्तरम् अस्ति देहादि व्यतिरिक्तः संसारी कर्ता भोक्ता आत्मा इति अपरे इमे नैयायिकाः। आत्मा कश्चिदस्ति संसारी वर्तते सः वास्तविकः तस्य संसारो वर्तते तस्मिन् कर्तृत्वं वर्तते भोक्तृत्वं वर्तते सः देहादि व्यतिरिक्तः वर्तते इति नैयायिकाः वदन्ति। भोक्तैव केवलं न कर्ता इत्येके इमे सांख्याः। आत्मनि कर्तृत्वं नास्ति प्रकृतिः कर्त्री इति तेषां मतं। कर्तृत्वम् आत्मनि नास्ति किन्तु भोक्तैव केवलम् आत्मा इति तेषां मतं वर्तते। एतावत्पर्यन्तं जीवात्मस्वरूपविषये कथं मतभेदः अस्ति इति संगृहीतं वर्तते। तदेव अत्र वदन्ति पश्यन्तु। तत्र भामतीं पठामि अहं। तत्र त्वं पदार्थे तावद् विप्रतिपत्तिः दर्शयति देहमात्रम् इत्यादिना भोक्तैव केवलं न कर्ता इत्यन्तेन। इतः परं तत्त्वमसि इति वाक्यस्य यदा अर्थः अस्माभिः उच्यते तदानीं त्वं पदेन किं स्वीकर्तव्यं त्वं पदस्य अर्थः कः इति खलु तत्र चर्चा वर्तते। त्वं पदेन किं देहः स्वीकर्तुं शक्यते किम् इन्द्रियाणि स्वीकर्तुं शक्यन्ते उत मनः स्वीक्रियताम् अथवा शून्यमेव स्वीक्रियताम् इति तैः वादिभिः किञ्चित् चिन्तितं खलु। तेषु सर्वेषु अपि पक्षेषु कश्चित् दोषो वर्तते। सः दोषः भामतीकारैः संक्षेपेण संग्रहेण निरूप्यते। पश्यन्तु। अत्र देहेन्द्रियमनः क्षणिकविज्ञानचैतन्यपक्षे न तत्पदार्थनित्यत्वादयः त्वं पदार्थेन सम्बध्यन्ते योग्यताविरहात्। त्वं तदेव असि इति खलु वक्तव्यम्। त्वं पदार्थस्य तत्पदार्थेन सह अभेदः ऐक्यं खलु वक्तव्यम्। तत्पदार्थः कीदृशः इत्युक्ते नित्यत्वाद्युपेतः वर्तते। त्वं पदार्थेन यदि मया देहः स्वीक्रियते तर्हि देहे किं नित्यत्वं तत्र युज्यते सम्बध्यते वा न। मनसः किं नित्यत्वं युज्यते वा न युज्यते। क्षणिकं विज्ञानम् आत्मा इति ये वदन्ति येषां मते त्वं पदार्थः क्षणिकं विज्ञानं तेषां मते तत्पदार्थस्य यत् नित्यत्वं तत् तत्र युज्यते वा। कथं तर्हि तत्त्वं पदार्थयोः अभेदः स्यात् इति कश्चित् प्रश्नः वर्तते। यथा वह्निना सिञ्चति इत्यत्र योग्यताविरहः वर्तते तत्र सेकस्य वह्निकरणकत्वं यथा न उपपद्यते तद्वत् देहस्य नित्य तत्पदार्थेन सह अभेदोपि न उपपद्यते। तदेव वदन्ति अत्र देहेन्द्रिय मनः क्षणिक विज्ञान चैतन्य पक्षे न तत्पदार्थ नित्यत्वादयः त्वं पदार्थेन सम्बध्यन्ते योग्यता विरहात्। शून्य पक्षेपि इदानीं त्वं पदस्य अर्थः कः इत्युक्ते आत्मा इत्यर्थः इति वक्तव्यं। जीवात्मा स च शून्यमेव इति यदि शून्यवादिनः बौद्धाः वदेयुः तर्हि तन्मते कः दोषः। शून्यपक्षेपि सर्वोपाख्यारहितम् अपदार्थः कथं तत्त्वमोह गोचरः। भोः त्वं पदस्य अर्थः कः इति मया पृष्टं। शून्यम् इति त्वया उच्यते। शून्यं यत् वर्तते अत्यन्तम् असत् यत् वर्तते तत् कस्यापि पदस्य अर्थः एव न भवितुम् अर्हति। उपाख्यारहितत्वम् असत्त्वं ये केनापि पदेन तत् शक्त्या वृत्त्या बोधयितुं न शक्यते कयापि वृत्त्या बोधयितुं न शक्यते अतएव खलु असदित्युच्यते। तर्हि इदम् अवश्यं जानन्तु त्वं पदस्य अर्थः कः इति पृष्टं। शून्यं त्वं पदस्य अर्थः न भवति यतोहि शून्यं कस्यापि पदस्य अर्थः न। शून्यम् इति पदस्यापि शून्यम् इति अर्थः न। शून्यम् इति पदस्य अभाववान् अथवा अभाववत् इत्यर्थः न तु अभावः अर्थः इति सम्यक् ज्ञातव्यम्।
शून्यपक्षेऽपि सर्वोपाख्यारहितम् अपदार्थः कथं तत्त्वमोह गोचरः? तत्पदस्य वा त्वंपदस्य वा सः शक्यार्थो वा लक्ष्यार्थो वा न भवति किल। सः अपदार्थः। पश्यन्तु, असत् इति कश्चित् पदार्थो वर्तते इति उच्यते वा अस्माभिः? मिथ्या पदार्थः कश्चित् अस्ति, सत् पदार्थः इति कश्चित् अस्ति। असद् इति कोऽपि पदार्थो वा तत्र अर्थः नास्ति इति खलु, शब्दमात्रं वर्तते, अर्थो नास्ति इति खलु वयं वदामः। तर्हि अपदार्थः कथं तत्त्वमोर्गोचरो भवति इति। किञ्च पश्यन्तु, इतः परं नैयायिकानां मतं यैरुच्यते आत्मनि कर्तृत्वमस्ति भोक्तृत्वमस्ति, तर्हि तेषां मतेऽपि तत्त्वमसि इत्यत्र उच्यमानः अभेदः, तत्त्वं पदार्थयोः यत् ऐक्यमुच्यते तत् नैयायिकमतेऽपि नोपपद्यते। कुतः इत्युक्ते त्वं पदार्थः कीदृशः? कर्ता भोक्ता संसारी आत्मा देहादि व्यतिरिक्तः इति तेन उक्तं, किन्तु तत्र कर्तृत्वं वर्तते भोक्तृत्वं वर्तते इति उच्यते। इदानीं कर्तृत्वं वर्तते इत्युक्ते कृतिमान् हि कर्ता, कृतिमत्वं कर्तृत्वम् इत्युक्ते तत्र अन्तःकरणवृत्तयः, कृतिमत्वं कर्तृत्वम् इत्युक्ते अन्तःकरणवृत्तयः सन्ति। तर्हि कश्चित् परिणामो जायते इति अभिप्रायः। अस्माकं मते अंतःकरणवृत्तिः कर्तृत्वं, क्षम्यतां नैयायिकानां मते चिन्तनीयं चेत् आत्मनि समवायसम्बन्धेन कर्तृत्वं वर्तते इति ते वदन्ति। किन्तु पश्यन्तु, क्लेशः कः इत्युक्ते सर्वदा आत्मनि कृतिः भवति इति तैरपि नाङ्गीक्रियते। जन्या कृतिः आत्मनि वर्तते इति तदभिप्रायः। तर्हि किम् आगतम् इत्युक्ते कदाचित् आत्मनि कर्तृत्वम् अस्ति, कदाचित् कर्तृत्वं नास्ति, कदाचित् भोक्तृत्वम् अस्ति, कदाचित् भोक्तृत्वं नास्ति इति स्थितिः। तर्हि उपयन् अपयन् धर्मः विकरोति हि धर्मिणम् इति न्यायेन तस्य यस्मिन् आत्मनि समवायसम्बन्धेन कर्तृत्वं वर्तते इति नैयायिकाः वदन्ति, तस्य आत्मनः परिणामित्वं स्यात्। परिणामित्वम् अस्ति चेत् तत्र अनित्यत्वमेव आयाति। कुतः? अस्माकं तत्पदार्थः कीदृशः? कूटस्थनित्यः अविकारी नित्यः। नैयायिकानां मते तु कर्तृत्वपरिणामः भोक्तृत्वपरिणामः आत्मनि अस्ति। तर्हि तादृशस्य जीवात्मनः तत्पदार्थेन सह ऐक्यं नैव उपपद्यते इति एते वदन्ति। पश्यन्तु, कर्तृभोक्तृस्वभावस्यापि परिणामितया तत्पदार्थ नित्यत्वादि असंगतिरेव इति उक्तं। तर्हि नैयायिकस्य मतं जातं। सांख्यानां मते कर्तृत्वं नास्ति किन्तु भोक्तृत्वम् अस्ति खलु। तर्हि भोक्तृत्वपरिणामः अस्ति। तर्हि परिणामित्वम् आगतम् इत्युक्ते अविकारी नित्यत्वं, कूटस्थनित्यत्वं नैव वक्तुं शक्यते। तर्हि समानो दोषः भवति। कर्तृत्वे अपि अकर्तृत्वे अपि भोक्तृत्वपक्षे इत्युक्ते सांख्यानां पक्षे इति यावत्, अकर्तृत्वे अपि भोक्तृत्वपक्षे परिणामितया नित्यत्वादि असंगतिः। अस्तु, कर्तृत्वं मास्तु भोक्तृत्वं मास्तु, किन्तु नानात्वं भवतु। जीवनानात्वपक्षः यदि स्वीक्रियते, अनेके जीवाः संसारिणः सन्ति इति स्वीक्रियते चेत् कः दोषः इति अग्रिमपङ्क्तौ वर्तते। अभोक्तृत्वेपि नानात्वेन अवच्छिन्नत्वात् अनित्यत्वादि प्रसक्तौ अद्वैतहानाच्च तत्पदार्थ असंगतिः तदवस्था एव। किंचित् सम्यक् तत्र ज्ञातव्यम्। अनेके जीवाः परस्परं भिन्नाः सन्ति इत्युच्यते चेत् अनन्तत्वम् आत्मनः अपरिच्छिन्नत्वं न वक्तुं शक्यते। कुतः इत्युक्ते त्रिविध परिच्छेद शून्यत्वं किल अपरिच्छिन्नत्वं, तत्र वस्तु परिच्छेदोऽपि कश्चिदस्ति। इदानीम् अनेके जीवात्मानः मया स्वीकृताः चेत् तेषां परस्परं वस्तु परिच्छेदः आयाति। स्वभिन्नं वस्तु किञ्चित् वर्तते चेत् तेन वस्तुना इदं वस्तु परिच्छिन्नमेव भवति। तर्हि अनेकात्मवादः यदि स्वीक्रियते तर्हि अपरिच्छिन्नत्वं वक्तुं न शक्यते। अपरिच्छिन्नत्वं वक्तुं न शक्यते चेत् नित्यत्वं तावत् नैव आयाति इति तैरुक्तम्। अभोक्तृत्वेपि नानात्वेन अवच्छिन्नत्वात्, तर्हि अवच्छिन्नाः एव ते भवन्ति, निरवच्छिन्नाः न भवन्ति इति यावत्। अवच्छिन्नत्वात् अनित्यत्वादि प्रसक्तिः अस्ति, अद्वैतहानिश्च अस्ति। एकमेव अद्वितीयं तत्पदार्थः कीदृशः? एकमेव अद्वितीयं ब्रह्म इति वक्तव्यमस्ति। किन्तु इदानीम् अनेके जीवाः सत्यभूताः स्वीकृताश्चेत् तत्र अद्वैतहानिः इत्यपि आयाति। अतः तत्पदार्थेन सह एतादृशस्य जीवात्मनः सम्बन्धो न भवति इति जातम्। त्वं पदार्थ विप्रतिपत्त्या च तत्पदार्थेऽपि विप्रतिपत्तिः दर्शिता।
त्वं पदार्थे एतावत्यः विप्रतिपत्तयः सन्ति इति प्रदर्शितं किल, तेन तत्पदार्थस्य पर्यवसानं कुत्र भवति, तत्पदार्थेऽपि विप्रतिपत्तिरस्ति इत्यत्रैव पर्यवसानं भवति। कथम् इति पश्यामः। तत्र द्वेधा तत्र निरूपणमस्ति। द्वेधा निरूपणम् इत्युक्ते मतद्वयं, नास्तिकानां मीमांसकानां च किञ्चित् मतं। वेद अप्रामाण्यवादिनः हि लौकायतिकादयः तत्पदार्थ प्रत्ययं मिथ्येति मन्यन्ते। तत्त्वमसि इति वाक्यं वर्तते। तत्पदार्थः कः इत्युक्ते कञ्चित् आस्तिकं पृच्छन्तु, सः किं वदेत्, ईश्वरः तत्पदार्थः। सः ईश्वरः कीदृशः इत्यत्र अस्तु नाम विप्रतिपत्तिः, किन्तु तत्पदार्थः कश्चिदस्ति इति तु आस्तिकाः अङ्गीकुर्वन्ति। एते नास्तिकाः चार्वाकाः किं वदन्ति, तत्पदार्थप्रत्ययं मिथ्या, तेषां मते ईश्वरो नास्ति किल, तर्हि तद्विषयकं ज्ञानमस्ति चेत् तद् बाधितार्थविषयकं भवति, अतः अप्रमाणं भवति। अतः लौकायतिकाः तथा निरूपणं कुर्वन्ति। किञ्च आस्तिकेषु ये मीमांसकाः सन्ति तेऽपि किं वदन्ति, तत्पदार्थम् औपचारिकम् अविवक्षितं वा मन्यन्ते। इदम् अवश्यं ज्ञातव्यम्। तेषां मते ईश्वरो नास्ति इति बहुधा प्रचारः जातः अस्ति, किन्तु इदं जानन्तु, ईश्वरो नास्ति इति साक्षात् तैः कुत्रापि न उक्तमस्ति मीमांसकैः। तत्र ईश्वरबोधकानि वेदवाक्यानि यानि सन्ति तेषाम् अन्यत्र तात्पर्यम् अस्ति इति वदन्ति, स्वार्थे तात्पर्यं नास्ति इति वा वदन्ति, औपचारिकं कञ्चित् पदार्थं स्वीकुर्वन्ति इति स्थितिः। पश्यन्तु, वेदप्रामाण्यवादिनः अपि औपचारिकं तत्पदार्थम् अविवक्षितं वा मन्यन्ते। तत्पदार्थम् औपचारिकम् इति वा मन्यन्ते, अविवक्षितम् इति वा मन्यन्ते। तत्र वेदप्रामाण्यवादिनः इत्यनेन पूर्वमीमांसकाः एव स्वीकर्तव्याः इति कल्पतर्वादौ स्पष्टमस्ति। वेदप्रामाण्यवादिनः नैयायिकाः अपि भवन्ति, साङ्ख्याः अपि भवन्ति, वेदान्तिनः अपि भवन्ति, तैस्तु तथा न उच्यते खलु इति तत्र प्रश्नो नास्ति। अत्र मीमांसकानामेव विशिष्य ग्रहणं कृतमस्ति, यतोहि तैरेव ईश्वरप्रतिपादकस्य वाक्यस्य तत्र स्वार्थे तात्पर्यं नास्ति इति उच्यते। पश्यन्तु, तदेवं त्वं पदार्थ विप्रतिपत्तिद्वारा तत्पदार्थे विप्रतिपत्तिं सूचयित्वा साक्षात् तत्पदार्थे विप्रतिपत्तिमाह। इतः परं भाष्ये किमस्ति, साक्षात् तत्पदार्थस्य स्वरूपं कीदृशम् इत्यत्र विप्रतिपत्तिः वर्तते। मूलं पठामि। अस्ति देहादि व्यतिरिक्तः संसारी कर्ता भोक्ता, क्षम्यताम्, अन्यद्वाक्यमेव पठितं मया। वाक्यमिदमस्ति, अस्ति तद्व्यतिरिक्तः ईश्वरः सर्वज्ञः सर्वशक्तिरिति केचित्, आत्मा स भोक्तुः इति अपरे। प्रथमं वाक्यं नैयायिकानां, द्वितीयं वाक्यम् अद्वैतिनाम् इति स्थितिः। पश्यन्तु, तत्पदार्थे विप्रतिपत्ति, साक्षात् तत्पदार्थे विप्रतिपत्तिम् आह। अस्ति तद्व्यतिरिक्तः, अत्र तत्पदेन किं स्वीकर्तव्यं, जीवात्मा स्वीकर्तव्यः। जीवात्मव्यतिरिक्तः कश्चित् ईश्वरः अस्ति इति नैयायिकाः वदन्ति। तदेव तदिति जीवात्मनः परामृशति। द्वितीया बहुवचनम् अपेक्षितं। केषुचित् पुस्तकेषु जीवात्मानः इति वर्तते। तत् इत्यनेन भाष्यकारः जीवात्मानं परामृशति इति एकवचने प्रयोगः स्यात्, जीवात्मनः परामृशति इति बहुवचने प्रयोगः अस्ति। तर्हि तद्व्यतिरिक्तः इत्युक्ते जीवव्यतिरिक्तः कश्चित् ईश्वरः अस्ति इति अभिप्रायः। अग्रिमं वाक्यं सरलं वर्तते, न केवलं शरीरादिभ्यः जीवात्मभ्यः अपि व्यतिरिक्तः। केवलं देहादिव्यतिरिक्तः एव ईश्वरः अस्ति इति न, जीवात्मव्यतिरिक्तः अपि ईश्वरः अस्ति। स च कीदृशः, स च सर्वस्यैव जगतः ईष्टे नियामकः, सर्वस्य जगतः ईशिता सः वर्तते। पश्यन्तु, तस्य ऐश्वर्यं वर्तते, सः नियामकः, शासनं कर्तुं क्षमः इति बोधयितुं तस्य स्वाभाविकं रूपद्वयम्। अस्माभिरपि इत्युक्ते वेदान्तिना अपि तत्र ईश्वरः सर्वज्ञः सर्वशक्तिरिति अङ्गीक्रियते, किन्तु तत् तस्य अविद्योपाधिकं रूपम् इति अस्माभिः ह्यः एव पठितं। नैयायिकानां मते तु ईश्वरस्य सर्वज्ञत्वं सर्वशक्तित्वं च स्वाभाविकम्। अतः अस्य विशेषणस्य अस्यां पङ्क्तौ, अग्रिमपङ्क्तौ यत् विशेषणमस्ति तस्य किञ्चित् सार्थक्यमस्ति। ऐश्वर्यसिद्ध्यर्थं स्वाभाविकम् अस्य रूपद्वयम् उक्तम्, सर्वज्ञः सर्वशक्तिरिति।
पश्यन्तु अस्माभिरपि ईश्वरस्य सर्वज्ञत्वं सर्वशक्तित्वम् अङ्गीक्रियते किन्तु तत् स्वाभाविकं नास्ति औपाधिकमस्ति इति अद्वैतिनः वदन्ति तार्किकाः किं वदन्ति सर्वज्ञत्वं सर्वशक्तित्वं च स्वाभाविकं वर्तते ईश्वरस्य इति ऐश्वर्यसिद्ध्यर्थं स्वाभाविकम् अस्य रूपद्वयम् उक्तं सर्वज्ञः सर्वशक्तिरिति तस्य पश्यन्तु अग्रिमपङ्क्तौ शोधनं वर्तते शोधनम् इत्युक्ते एकं पंक्चुएशन मार्क फुल स्टॉप एव स्थापनीयं वर्तते किन्तु अत्यन्तम् अपेक्षितस्थले एव तत् स्थापनीयमस्ति अन्यथा अत्यन्तं महान् भ्रमः स्यात् अहं यथा पठामि तथा कृपया कुर्वन्तु तस्यापि जीवात्मभ्योऽपि व्यतिरेकात् न त्वं पदार्थेन सामानाधिकरण्यम् इति फुल स्टॉप स्वमतमाह इति अग्रिमा पंक्तिः मिलित्वा कृपया तन्न बहुषु पुस्तकेषु तत्र फुल स्टॉप नास्ति अतः महान् भ्रमो भवति तथा न कुर्वन्तु पश्यन्तु इदानीं नैयायिकानामपि मतं सम्यक् नास्ति इति वक्तव्यं कुतः तत्त्वमसि इत्यत्र अभेदः वक्तव्यः अस्ति खलु तर्हि अयं जीवात्मना अङ्गीकृतः तर्हि तत्त्वमसि इत्यत्र सामानाधिकरण्यं कथं वा उपपद्येत तदेव ते पृच्छन्ति तस्यापि सर्वज्ञस्य सर्वशक्तेः ईश्वरस्यापि जीवात्मभ्यः व्यतिरेकात् भिन्नत्वात् किं न उपपद्यते न त्वं पदार्थेन सामानाधिकरण्यं तत्पदार्थस्य उपपद्यते इति अस्ति द्वयोरभेदः कदा स्यात् तद्व्यतिरिक्तम् ईश्वरं यदि अङ्गीकरोति तर्हि कथं वा तद्वक्तुं शक्यते इति नैयायिकानां मतं खण्डितम् एतावता स्वमतम् आह इदं वेदान्तिनां मतम् आत्मा स भोक्तुः भोक्तुः जीवात्मनः सह ईश्वरः आत्मा स्वरूपं द्वयोरत्यन्त ऐक्यमस्ति इति वेदान्तिनाम् अभिप्रायः अस्ति अत्यन्तं सरलः विचारः पंक्तिं पठामि भोक्तुः जीवात्मनः अविद्योपाधिकस्य सह ईश्वरः तत्पदार्थः आत्मा त्वं पदार्थस्य आत्मा स्वरूपं भवति तत्पदार्थः त्वं पदार्थः कः भोक्ता जीवात्मा तस्य जीवत्वं स्वाभाविकं वा संसारित्वं स्वाभाविकं वा न किन्तु औपाधिकं कः उपाधिः अविद्यैव तत्र उपाधिः तर्हि अविद्योपाधिकस्य भोक्तुः जीवात्मनः सः ईश्वरः आत्मा भवति स्वरूपं भवति तदेव उक्तम् आत्मा स भोक्तुः इति वाक्येन ततः किं सिद्ध्यति ततः ईश्वरात् अभिन्नः जीवात्मा इति अभेदः तयोर्विवक्षितः अस्ति इति अवगम्यते उदाहरणं प्रसिद्धं परमाकाशादिव घटाकाशादयः घटाकाशः किं महाकाशात् भिद्यते न भिद्यते सः भेदः वास्तविकः नास्ति किन्तु औपाधिकः वर्तते तर्हि घटाकाश परमाकाशयोः अत्यन्त अभेदः एव वर्तते भेदस्तु काल्पनिकः वर्तते यथा तथा जीवात्म ईश्वरयोः जीवब्रह्मणोः भेदः काल्पनिकः वर्तते अभेदस्तु वास्तविकः वर्तते इति एतावत्पर्यन्तं विप्रतिपत्तिः कीदृशी अस्ति तत्पदार्थे वा त्वं पदार्थे वा इति विस्तरेण दर्शितम् अस्ति इतः परं जिज्ञासाधिकरणस्य उपसंहारग्रन्थः आरभ्यते पश्यामः विप्रतिपत्तिः उपसंहरन् विप्रतिपत्ति बीजम् आह एतावत्पर्यन्तं विप्रतिपत्तिः दर्शितवन्तः भाष्यकाराः इतः परं विप्रतिपत्तेः किं बीजं किं मूलम् इति वदन्ति मूले अस्ति मूलपङ्क्तिं पठामि एवं बहवः विप्रतिपन्नाः कुतः विप्रतिपन्नाः विप्रतिपत्तेः बीजं किं युक्तिवाक्य तदाभास समाश्रयाः सन्तः युक्ति युक्त्याभास वाक्य वाक्याभास समाश्रयणमेव तत्र विप्रतिपत्तौ बीजं किमर्थं विप्रतिपत्तिः जायते कस्यचित् युक्त्याभासं श्रुत्वा खलु विप्रतिपत्तिः जायते पश्यन्तु कश्चित् कस्मिन्नपि मते यस्य आग्रहो नास्ति अभिनिवेशो नास्ति सः तदीयं मतमपि शृणोति अन्यस्यापि मतं शृणोति मतद्वयमपि श्रुत्वा अस्य संशयः भवितुम् अर्हति किल
केनचित् युक्तिः समीचीना प्रतिपादिता, केनचित् तु युक्त्याभासः एव प्रतिपादितः, किन्तु यः विचारम् एतावता न कृतवान् सः द्वयमपि श्रुत्वा विप्रतिपन्नो भवति इति स्थितिः। तर्हि विप्रतिपत्तेः बीजं किम्? एतादृश युक्तियुक्त्याभास वाक्यवाक्याभास समाश्रयणमेव तत्र विप्रतिपत्तौ बीजं। तदेव एतैरुक्तं विप्रतिपत्तिः उपसंहरन् विप्रतिपत्तिबीजम् आह एवं बहवः इति। युक्ति युक्त्याभास वाक्य वाक्याभास समाश्रयाः सन्तः इति योजना। इदं किमर्थं वक्तव्यम् इत्युक्ते वाक्ये किमस्ति? युक्ति वाक्य तदाभास समाश्रयाः। तर्हि युक्ति युक्त्याभास वाक्य वाक्याभासं भासं ये स्वीकुर्वन्ति, ये अभ्युपगच्छन्ति, तेषामेव तत्र विप्रतिपत्तिः जायते। इदमेव विप्रतिपत्तौ बीजम्। अस्तु, सन्तु नाम विप्रतिपत्तयः। तज्जन्यः संशयः अपि अस्तु, तावतापि ब्रह्ममीमांसा किमर्थमारभ्यते इति अग्रिमः प्रश्नः। ननु सन्तु विप्रतिपत्तयः तन्निमित्तश्च संशयः, तथापि किमर्थं ब्रह्ममीमांसा आरभ्यते? भोः, तत्पदस्य कः अर्थः, त्वंपदस्य कोऽर्थः इत्यत्र सन्तु वादिनां विप्रतिपत्तयः। तज्जन्यः संशयः अपि अस्तु, ब्रह्ममीमांसा शास्त्रं तदर्थं किम् आरम्भणीयं वा इत्युक्ते तत्र भाष्यकाराः उत्तरं वदन्ति, इत्यत आह तत्र अविचार्य इति। तत्र अविचार्य यत्किञ्चित् प्रतिपद्यमानः निःश्रेयसात् प्रतिहन्येत अनर्थञ्च इयात्। विचारम् अकृत्वा यत्किञ्चित् यदि स्वीकरोति तर्हि अवश्यं सः निःश्रेयसं प्राप्तुं न शक्नोति, अनर्थञ्च बहुधा प्राप्नोति इति स्थितिः। अतः विचार्य तत्र निर्णयः कर्तव्यो वर्तते इति आशयः। किमर्थं मीमांसा शास्त्रमारभ्यते इति प्रश्नः खलु। विप्रतिपत्तयः सन्तु, संशयश्च अस्तु नाम ब्रह्ममीमांसा किमर्थमारभ्यते इत्युक्ते अविचार्य यत्किञ्चित् स्वीकरोति चेत्, विचारं विना इच्छया किमपि मतम् अभ्युपगच्छति चेत् अनर्थं गच्छेत्, सः निःश्रेयसं प्राप्तुं न शक्नुयात् इति अभिप्रायः। तदेव वदन्ति, तत्त्वज्ञानाच्च निःश्रेयसाधिगमः न अतत्त्वज्ञानात् भवितुम् अर्हति, अपि च अतत्त्वज्ञानात् नास्तिक्ये सति अनर्थप्राप्तिः इत्यर्थः। यदि तत्त्वज्ञानम् अस्ति तर्हि निःश्रेयसं प्राप्तुं शक्नोति, यदि तस्य अतत्त्वज्ञानं वर्तते तर्हि सः नास्तिको भविष्यति, तर्हि तस्य अनर्थप्राप्तिः भविष्यति इत्यभिप्रायः। सूत्रतात्पर्यम् उपसंहरति तस्मादिति। मूले मया भाष्यपङ्क्तिः पठ्यते, तस्मात् ब्रह्मजिज्ञासोपन्यासमुखेन वेदान्तवाक्यमीमांसा तदविरोधितर्कोपकरणा निःश्रेयसप्रयोजना प्रस्तूयते। इदानीं सूत्रतात्पर्यं तत्र संगृह्य उच्यते तस्मादिति। इदानीं वेदान्तमीमांसा नाम का इति सम्यक् जानन्तु। वेदान्तमीमांसा तावत् तर्कः एव। तर्कः इत्युक्ते केवलं व्याप्यारोपेण व्यापकारोपस्तर्कः इति नास्ति, तत्र अनुमानम् अर्थापत्तिश्च अत्र तर्कपदेन स्वीकर्त अर्थापत्तिः अनुमानमेतत् सर्वमपि प्रमाणं तत्र तर्कपदेन स्वीकर्तुं शक्यते। केवलं व्याप्यारोपेण व्यापकारोपस्तर्कः इति तावन्मात्रम् अत्र न स्वीकर्तव्यं। वेदान्तमीमांसा तावत् तर्क एव। तर्हि त एव तर्काः स्वीकर्तव्याः, अन्ये न वा इत्युक्ते तदविरोधिनश्च ये अन्येऽपि तर्काः के ते? अध्वरमीमांसायां न्याये च वेद प्रत्यक्षादि प्रामाण्य परिशोधनादिषु उक्ताः ते उपकरणं यस्याः सा तथोक्ता। अध्वरमीमांसायाम् इत्युक्ते पूर्वमीमांसायामपि वाक्यार्थ निर्णयार्थं वाक्यानां तात्पर्यं ज्ञातुं ये न्यायाः तत्र व्युत्पादिताः सन्ति, न्यायशास्त्रे वा ये न्यायाः व्युत्पादिताः सन्ति, ते सर्वेपि वेदान्त अविरोधिनः तर्काः सर्वेपि अस्माभिः उपादेयाः सन्ति। वेदस्य प्रामाण्य संरक्षणार्थं ये न्यायाः परिशोधिताः ते सर्वेपि स्वीकर्तव्याः सन्ति इति जातम्। तस्मात् तत्र इदं स्मर्तव्यं, यैरिमे गुरुभिः पूर्वं पदवाक्यप्रमाणशः व्याख्याताः सर्ववेदान्ताः तान् नित्यं प्रणतोऽस्म्यहम् इति स्वयं भाष्यकाराः आहुः। तर्हि पदशास्त्रे प्रमाणशास्त्रे वाक्यशास्त्रे च ये न्यायाः तात्पर्यनिर्णयार्थम् उपात्ताः सन्ति ते सर्वेपि श्रुत्यविरुद्धाः सर्वेपि स्वीकर्तुं शक्यन्ते इति स्थितिः।
तस्मात् परमनिश्रेयस साधन ब्रह्मज्ञान प्रयोजना परमनिश्रेयसं मोक्षः तत्साधनं ब्रह्मज्ञानं तत् ब्रह्मज्ञानं प्रयोजनं यस्याः ब्रह्ममीमांसायाः सा ब्रह्ममीमांसा परमनिश्रेयस साधन ब्रह्मज्ञान प्रयोजना तादृशी या ब्रह्ममीमांसा सा आरब्धव्या इति एतावता सिद्धम् अस्ति। अन्तिमां पंक्तिं पुनः पठामि। तस्मात् परमनिश्रेयस साधन ब्रह्मज्ञान प्रयोजना ब्रह्ममीमांसा आरब्धव्या इति सिद्धम् इति जिज्ञासाधिकरणं। यथामति जिज्ञासाधिकरणं मया तत्र गुरोः अनुग्रहेण निरूपितं वर्तते। अत्र क्रमशः पुनः अवलोकनं कर्तव्यम्। आदौ अथ पदस्य कः अर्थः इति चिन्तितं, तत्र आनन्तर्यम् अर्थः इति अन्ततो गत्वा सिद्धान्तः मङ्गलमर्थः भवतु अधिकारार्थः भवतु इति सम्यक् पूर्वपक्षाः कृताः। अन्ततो गत्वा आनन्तर्यम् इति अर्थः निर्णीतः। अनन्तरम् एकः महान् विचारः, किमनन्तरं ब्रह्मजिज्ञासा, आनन्तर्यप्रतियोगी किम्, तत्र स्वाध्याय आनन्तर्यं तु समानमिति उक्तं। तत ऊर्ध्वं प्रश्नः आगतः, कर्मावबोधः अत्र विशेषः अस्ति। तर्हि कर्मणां कथम् उपयोगो भवितुम् अर्हति इति पूर्वपक्षी अपि बहु प्रयासं कृत्वा दर्शितवान्। अनन्तरं सिद्धान्तिना उक्तं कर्मणाम् आरादुपकारकत्वं वर्तते, साक्षात् मोक्षोपयोगित्वं नास्ति। तर्हि तैः तत्र सिद्धान्तिभिः केन क्रमेण तत्र कर्मणाम् उपयोगः अस्ति इति सम्यक् उपपादितम्। अनन्तरम् अतः इति शब्दस्य अर्थः उक्तः। तदनन्तरं ब्रह्मजिज्ञासा इत्यत्र समासविचारः कृतः। जिज्ञासापदस्य कोऽर्थः इति उक्तम्। अनन्तरं ब्रह्म प्रसिद्धं वा अप्रसिद्धं वा इत्यत्र विकल्पासहत्वादिति पूर्वपक्षिणा उक्तमासीत्। तत्र ब्रह्म प्रसिद्धं वर्तते किन्तु अजिज्ञास्यत्वं तु नास्ति इति अद्य सम्यक् उपपादितं वर्तते। तत्र ब्रह्मणि तत्पदार्थे वा त्वं पदार्थे वा कथं विप्रतिपत्तयः सन्ति इत्यपि उपपादितम्। एतावता जिज्ञासाधिकरणं परिसमाप्तं वर्तते। आचार्यः अत्र विप्रतिपत्तिः उक्ताः, तन्मध्ये श्रूयते वा? श्रूयते श्रूयते सम्यक्। तन्मध्ये समत्वमपि तत्र योजितमस्ति, समत्वमपि योजितवन्तः भाष्यकारः, किन्तु अन्ते बहवो विप्रतिपन्नाः युक्तिवाक् तद् आभाससमाश्रयाः सन्तः तत्र अविचार्य इत्यादि समत्वमपि तत्र अन्तर्भवति वा इति प्रश्नः। एवं तस्मिन् स्थले कल्पतरुकारैः किमुक्तम् इति पङ्क्तिं पठामि। अत्यन्तं सरलं वर्तते। आत्मा स भोक्तुः इति पक्षे मूलं युक्तिवाक्ये अन्यत्र तदाभासौ इति तैः विवेकः प्रदर्शितः वर्तते। इत्युक्ते स्वपक्षे युक्तिः वर्तते, वाक्यञ्च वर्तते। अन्येषां पक्षे युक्त्याभासः वर्तते, वाक्याभासः च वर्तते। अस्य कः अर्थः? कश्चित् अभिनिवेशरहितः येन स्वमतमितोपि न निश्चितं वर्तते, येन एतावता विचारः न कृतः वर्तते, कश्चित् सभ्यः कोमलमतिः पुरुषः वर्तते, सः प्रथमतः वादिनां मुखात् इमानि मतानि शृणोति चेत् सः न जानाति किं मतं समीचीनं, विचार्य एव तेन निर्णयः कर्तव्यः अस्ति। कदाचित् वेदान्तमतं श्रुत्वा इदम् असाधु इत्यपि प्रतीयेत, यतोहि वयं जानीमः ईश्वरानुग्रहः अस्ति चेदेव अद्वैतवासना भवति, अन्यथा तत्र महान् प्रमाणान्तरविरोधः आशङ्कितुं शक्यते इति स्थितिः। अतः स्वमतमपि तत्र योजितमस्ति। इदमस्य मतम् इदमस्य मतं सर्वमपि श्रुत्वा अवश्यं विप्रतिपत्तिः तज्जन्यः संशयश्च भवितुम् अर्हति इति भाष्यकाराणाम् आशयः अस्ति। अस्तु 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 आचार्य, धन्यवादः। अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्ता यस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्।